ॐ श्रीगणेशाय नमः। श्रीविष्णवे नमः। श्रीविष्णुस्तोत्रम्। देवा अपि भयात्तस्य रुद्राश्चैव ऋषयो नृप विचेरुरवनौ सर्वे बिभ्राणामानुषीं तनुं प्राप्त त्रैलोक्यराज्योऽसौ हिरण्यकशिपुः प्रजाः आहूय सर्वा राजेन्द्र वाक्यं चेदमभाषत। न यष्टव्यं न ह्योतव्यं न दातव्यं सुरान् प्रति युष्माभिरहमेवाद्य त्रैलोक्याधिपतिः प्रजाः ममैव पूजां कुरुत यज्ञदानादिकर्मणा ताश्च सर्वास्तथा चक्रुर्दैत्येन्द्रस्य भयान्नृप यत्रैवं क्रियमाणेषु त्रैलोक्यं सचराचरम् अधर्मयुक्तं सकलं बभूव नृपसत्तमा स्वधर्मलोपात् सर्वेषां पापे मतिरजायत। गते काले तु महते देवासेन्द्रा बृहस्पतिं नीतिज्ञं सर्वशास्त्रज्ञं प्रपच्छुर्विनयान्विताः हिरण्यकशिपोरस्य विनाशं मुनिसत्तमा त्रैलोक्यहारिणः शीघ्रं वधोपायं वदस्व नः। बृहस्पतिरुवाच शृणुध्वं मम वाक्यानि स्वपदा प्राप्तये सुराः प्रायो हिरण्यकशिपो क्षीणभागो महासुरः शोको नाशयति प्रज्ञां शोको नाशयति श्रुतं शोको मतिं नाशयति नास्ति शोकसमो रिपुः सोढुं शक्योऽग्निसम्बन्धः शस्त्रपर्शश्च दारुणः न तु शोकभवं दुःखं संसोढुं नृप शक्यते। कालान्निमित्ताच्च वयं लक्ष्म्यामस्तक्षयं सुराः बुधाश्च सर्वे सर्वत्र स्थिता वक्षन्ति नित्यशः अचिरादेव दुष्टोऽसौ नश्यत्येव परस्परम् देवानां तु परामृद्धिं स्वपदा प्राप्तिलक्षणाम् हिरण्यकशिपोर्नाशं शकुनानि वदन्ति मे। यत एव मतो देवाः सर्वे गच्छतमाचिरम् क्षीरोदस्योत्तरं तीरं प्रक्षुब्धो यत्र केशवः युष्माभिः संस्तुतो देवः प्रसन्नो भवितक्षणात् स हि प्रसन्नो दैत्यस्य वधोपायं वदिष्यति। इत्युक्तास्तेन देवास्ते साधु साध्वी तथा ब्रुवन् प्रीत्या च परया युक्ता गन्तुं चक्रुरथोद्यमम्। पुण्ये तिथौ शुभे लग्ने पुण्यं स्वस्ति च मङ्गलम् कारयित्वा मुनिवरै प्रस्थितास्ते दिवौकसः नासाय दुष्टदैत्यस्य स्वभूत्यै च नृपोत्तमम्। ते सर्वमग्नतः कृत्वा क्षीराब्धेरुत्तरं तटम्। देवा अपि भयात्तस्य रुद्राश्चैव ऋषयो नृप विचेरुरवनौ सर्वे बिभ्राणामानुषीं तनुं प्राप्त त्रैलोक्यराज्योऽसौ हिरण्यकशिपुः प्रजाः आहूय सर्वा राजेन्द्र वाक्यं चेदमभाषत। न यष्टव्यं न ह्योतव्यं न दातव्यं सुरान् प्रति युष्माभिरहमेवाद्य त्रैलोक्याधिपतिः प्रजाः ममैव पूजां कुरुत यज्ञदानादिकर्मणा ताश्च सर्वास्तथा चक्रुर्दैत्येन्द्रस्य भयान्नृप। यत्रैवं क्रियमाणेषु त्रैलोक्यं सचराचरम् अधर्मयुक्तं सकलं बभूव नृपसत्तमा। स्वधर्मलोपात् सर्वेषां पापे मतिरजायत। गते काले तु महते देवासेन्द्र बृहस्पतिं नीतिज्ञं सर्वशास्त्रज्ञं प्रपच्छुर्विनयान्विताः। हिरण्यकशिपोरस्य विनाशं मुनिसत्तमा। त्रैलोक्यहारिणः शीघ्रं वधोपायं वदस्व नः। बृहस्पतिरुवाच शृणुध्वं मम वाक्यानि स्वपदा प्राप्तये सुराः। प्रायो हिरण्यकशिपो क्षीणभागो महासुरः। शोको नाशयति प्रज्ञां शोको नाशयति श्रुतम्। शोको मतिं नाशयति नास्ति शोकसमो रिपुः। सोढुं शक्योऽग्निसम्बन्धः शस्त्रपर्शश्च दारुणः। न तु शोकभवं दुःखं संसोढुं नृप शक्यते। कालान्निमित्ताच्च वयं लक्ष्म्यामस्तक्षयं सुराः। बुधाश्च सर्वे सर्वत्र स्थिता वक्षन्ति नित्यशः। अचिरादेव दुष्टोऽसौ नश्यत्येव परस्परम्। देवानां तु परामृद्धिं स्वपदा प्राप्तिलक्षणाम्। हिरण्यकशिपोर्नाशं शकुनानि वदन्ति मे। यत एव मतो देवाः सर्वे गच्छतमाचिरम्। क्षीरोदस्योत्तरं तीरं प्रक्षुब्धो यत्र केशवः। युष्माभिः संस्तुतो देवः प्रसन्नो भवितक्षणात्। स हि प्रसन्नो दैत्यस्य वधोपायं वदिष्यति। इत्युक्तास्तेन देवास्ते साधु साध्वी तथा ब्रुवन्। प्रीत्या च परया युक्ता गन्तुं चक्रुरथोद्यमम्। पुण्ये तिथौ शुभे लग्ने पुण्यं स्वस्ति च मङ्गलम्। कारयित्वा मुनिवरै प्रस्थितास्ते दिवौकसः। नासाय दुष्टदैत्यस्य स्वभूत्यै च नृपोत्तमम्। ते सर्वमग्नतः कृत्वा क्षीराब्धेरुत्तरं तटम्। देवा अपि भयात् तस्य रुद्रास्ते वर्षयो नृप। विचेरुरवनौ सर्वे बिभ्राणामानुषीं तनुम्। प्राप्त त्रैलोक्यराज्योऽसौ हिरण्यकशिपुः प्रजाः। आहूय सर्वा राजेन्द्र वाक्यं चेदमभाषत। न यष्टव्यं न ह्योतव्यं न दातव्यं सुरान् प्रति। युष्माभिरहमेवाद्य त्रैलोक्याधिपतिः प्रजाः। ममैव पूजां कुरुत यज्ञदानादिकर्मणा। ताश्च सर्वास्तथा चक्रुर्दैत्येन्द्रस्य भयान्नृप। यत्रैवं क्रियमाणेषु त्रैलोक्यं सचराचरम्। अधर्मयुक्तं सकलं बभूव नृपसत्तमा। स्वधर्मलोपात् सर्वेषां पापे मतिरजायत। गते काले तु महते देवासेन्द्र बृहस्पतिं नीतिज्ञं सर्वशास्त्रज्ञं प्रपच्छुर्विनयान्विताः। हिरण्यकशिपोरस्य विनाशं मुनिसत्तमा। त्रैलोक्यहारिणः शीघ्रं वधोपायं वदस्व नः। बृहस्पतिरुवाच शृणुध्वं मम वाक्यानि स्वपदा प्राप्तये सुराः। प्रायो हिरण्यकशिपो क्षीणभागो महासुरः। शोको नाशयति प्रज्ञां शोको नाशयति श्रुतम्। शोको मतिं नाशयति नास्ति शोकसमो रिपुः। सोढुं शक्योऽग्निसम्बन्धः शस्त्रपर्शश्च दारुणः। न तु शोकभवं दुःखं संसोढुं नृप शक्यते। कालान्निमित्ताच्च वयं लक्ष्म्यामस्तक्षयं सुराः। बुधाश्च सर्वे सर्वत्र स्थिता वक्षन्ति नित्यशः। अचिरादेव दुष्टोऽसौ नश्यत्येव परस्परम्। देवानां तु परामृद्धिं स्वपदा प्राप्तिलक्षणाम्। हिरण्यकशिपोर्नाशं शकुनानि वदन्ति मे। यत एव मतो देवाः सर्वे गच्छतमाचिरम्। क्षीरोदस्योत्तरं तीरं प्रक्षुप्तो यत्र केशवः। युष्माभिः संस्तुतो देवः प्रसन्नो भवितक्षणात्। स हि प्रसन्नो दैत्यस्य वधोपायं वदिष्यति। इत्युक्तास्तेन देवास्ते साधु साध्वि तथा ब्रुवन्। प्रीत्या च परया युक्ता गन्तुं चक्रुरथोद्यमम्। पुण्ये तिथौ शुभे लग्ने पुण्यं स्वस्ति च मङ्गलम्। कारयित्वा मुनिवरै प्रस्थितास्ते दिवौकसः। नासाय दुष्टदैत्यस्य स्वभूत्यै च नृपोत्तमम्। ते सर्वमग्नतः कृत्वा क्षीराब्धेरुत्तरं तटम्। देवा अपि भयात्तस्य रुद्रास्ते वर्षयो नृप। विचेरुरवनौ सर्वे बिभ्राणामानुषीं तनुम्। प्राप्तत्रैलोक्यराज्योऽसौ हिरण्यकशिपुः प्रजाः। आहूय सर्वा राजेन्द्र वाक्यं चेदमभाषत। न यष्टव्यं न ह्योतव्यं न दातव्यं सुरान् प्रति। युष्माभिरहमेवाद्य त्रैलोक्याधिपतिः प्रजाः। ममैव पूजां कुरुत यज्ञदानादिकर्मणा। ताश्च सर्वास्तथा चक्रुर्दैत्येन्द्रस्य भयान्नृप। यत्रैवं क्रियमाणेषु त्रैलोक्यं सचराचरम्। अधर्मयुक्तं सकलं बभूव नृपसत्तमा। स्वधर्मलोपात् सर्वेषां पापे मतिरजायत। गते काले तु महते देवासेन्द्रा बृहस्पतिं। नीतिज्ञं सर्वशास्त्रज्ञं प्रपच्छुर्विनयान्विताः। हिरण्यकशिपोरस्य विनाशं मुनिसत्तमा। त्रैलोक्यहारिणः शीघ्रं वधोपायं वदस्व नः। बृहस्पतिरुवाच शृणुध्वं मम वाक्यानि स्वपदा प्राप्तये सुराः। प्रायो हिरण्यकशिपो क्षीणभागो महासुरः। शोको नाशयति प्रज्ञां शोको नाशयति श्रुतम्। शोको मतिं नाशयति नास्ति शोकसमो रिपुः। सोढुं शक्योऽग्निसम्बन्धः शस्त्रपर्शश्च दारुणः। न तु शोकभवं दुःखं संसोढुं नृप शक्यते। कालान्निमित्ताच्च वयं लक्ष्म्यामस्तक्षयं सुराः। बुधाश्च सर्वे सर्वत्र स्थिता वक्षन्ति नित्यशः। अचिरादेव दुष्टोऽसौ नश्यत्येव परस्परम्। देवानां तु परामृद्धिं स्वपदा प्राप्तिलक्षणाम्। हिरण्यकशिपोर्नाशं शकुनानि वदन्ति मे। यत एव मतो देवाः सर्वे गच्छतमाचिरम्। क्षीरोदस्योत्तरं तीरं प्रक्षुप्तो यत्र केशवः। युष्माभिः संस्तुतो देवः। प्रसन्नो भवितत्क्षणात्। स हि प्रसन्नो दैत्यस्य वधोपायं वदिष्यति। इत्युक्तास्तेन देवास्ते साधु साध्वि तथा ब्रुवन्। प्रीत्या च परया युक्ता गन्तुं चक्रुरथोद्यमम्। पुण्ये तिथौ शुभे लग्ने पुण्यं स्वस्ति च मङ्गलम्। कारयित्वा मुनिवरै प्रस्थितास्ते दिवौकसः। नासाय दुष्टदैत्यस्य स्वभूत्यै चन्द्रपोत्तमम्। ते सर्वमग्नतः कृत्वा क्षीराब्धेरुत्तरं तटम्। देवा अपि भयात् तस्य रुद्रास्ते वर्षयो नृप। विचेरुरवनौ सर्वे बिभ्राणामानुषीं तनुम्। प्राप्त त्रैलोक्यराज्योऽसौ हिरण्यकशिपुः प्रजाः। आहूय सर्वा राजेन्द्र वाक्यं चेदमभाषत। न यष्टव्यं न ह्योतव्यं न दातव्यं सुरान् प्रति। युष्माभिरहमेवाद्य त्रैलोक्याधिपतिः प्रजाः। ममैव पूजां कुरुत यज्ञदानादिकर्मणा। ताश्च सर्वास्तथा चक्रुर्दैत्येन्द्रस्य भयान्नृप। यत्रैवं क्रियमाणेषु त्रैलोक्यं सचराचरम्। अधर्मयुक्तं सकलं बभूव नृपसत्तमा। स्वधर्मलोपात् सर्वेषां पापे मतिरजायत। गते काले तु महते देवासेन्द्र बृहस्पतिं। नीतिज्ञं सर्वशास्त्रज्ञं प्रपच्छुर्विनयान्विताः। हिरण्यकशिपोरस्य विनाशं मुनिसत्तमा। त्रैलोक्यहारिणः शीघ्रं वधोपायं वदस्व नः। बृहस्पतिरुवाच शृणुध्वं मम वाक्यानि स्वपदा प्राप्तये सुराः। प्रायो हिरण्यकशिपो क्षीणभागो महासुरः। शोको नाशयति प्रज्ञां शोको नाशयति श्रुतं। शोको मतिं नाशयति नास्ति शोकसमो रिपुः। सोढुं शक्योऽग्निसम्बन्धः शस्त्रपर्शश्च दारुणः। न तु शोकभवं दुःखं संसोढुं नृप शक्यते। कालान्निमित्ताच्च वयं लक्ष्म्यामस्तक्षयं सुराः। बुधाश्च सर्वे सर्वत्र स्थिता वक्षन्ति नित्यशः। अचिरादेव दुष्टोऽसौ नश्यत्येव परस्परम्। देवानां तु परामृद्धिं स्वपदा प्राप्तिलक्षणाम्। हिरण्यकशिपोर्नाशं शकुनानि वदन्ति मे। यत एव मतो देवाः सर्वे गच्छतमाचिरम्। क्षीरोदस्योत्तरं तीरं प्रक्षुब्धो यत्र केशवः। युष्माभिः संस्तुतो देवः प्रसन्नो भवितत्क्षणात्। स हि प्रसन्नो दैत्यस्य वधोपायं वदिष्यति। इत्युक्तास्तेन देवास्ते साधु साध्वि तथा ब्रुवन्। प्रीत्या च परया युक्ता गन्तुं चक्रुरथोद्यमम्। पुण्ये तिथौ शुभे लग्ने पुण्यं स्वस्ति च मङ्गलम्। कारयित्वा मुनिवरै प्रस्थितास्ते दिवौकसः। नासाय दुष्टदैत्यस्य स्वभूत्यै चन्द्रपोत्तमम्। ते सर्वमग्नतः कृत्वा क्षीराब्धेरुत्तरं तटम्। देवा अपि भयात् तस्य रुद्रास्ते वर्षयो नृप। विचेरुरवनौ सर्वे बिभ्राणामानुषीं तनुम्। प्राप्त त्रैलोक्यराज्योऽसौ हिरण्यकशिपुः प्रजाः। आहूय सर्वा राजेन्द्र वाक्यं चेदमभाषत। न यष्टव्यं न ह्योतव्यं न दातव्यं सुरान् प्रति। युष्माभिरहमेवाद्य त्रैलोक्याधिपतिः प्रजाः। ममैव पूजां कुरुत यज्ञदानादिकर्मणा। ताश्च सर्वास्तथा चक्रुर्दैत्येन्द्रस्य भयान्नृप। यत्रैवं क्रियमाणेषु त्रैलोक्यं सचराचरम् अधर्मयुक्तं सकलं बभूव नृपसत्तमा। स्वधर्मलोपात् सर्वेषां पापे मतिरजायत। गते काले तु महते देवासेन्द्र बृहस्पतिं नीतिज्ञं सर्वशास्त्रज्ञं प्रपच्छुर्विनयान्विताः। हिरण्यकशिपोरस्य विनाशं मुनिसत्तमा। त्रैलोक्यहारिणः शीघ्रं वधोपायं वदस्व नः। बृहस्पतिरुवाच शृणुध्वं मम वाक्यानि स्वपदा प्राप्तये सुराः। प्रायो हिरण्यकशिपो क्षीणभागो महासुरः। शोको नाशयति प्रज्ञां शोको नाशयति श्रुतम्। शोको मतिं नाशयति नास्ति शोकसमो रिपुः। सोढुं शक्योऽग्निसम्बन्धः शस्त्रपर्शश्च दारुणः। न तु शोकभवं दुःखं संसोढुं नृप शक्यते। कालान्निमित्ताच्च वयं लक्ष्म्यामस्तक्षयं सुराः। बुधाश्च सर्वे सर्वत्र स्थिता वक्षन्ति नित्यशः। अचिरादेव दुष्टोऽसौ नश्यत्येव परस्परम्। देवानां तु परामृद्धिं स्वपदा प्राप्तिलक्षणाम्। हिरण्यकशिपोर्नाशं शकुनानि वदन्ति मे। यत एव मतो देवाः सर्वे गच्छतमाचिरम्। क्षीरोदस्योत्तरं तीरं प्रक्षुब्धो यत्र केशवः। युष्माभिः संस्तुतो देवः प्रसन्नो भवितक्षणात्। स हि प्रसन्नो दैत्यस्य वधोपायं वदिष्यति। इत्युक्तास्तेन देवास्ते साधु साध्वी तथा ब्रुवन्। प्रीत्या च परया युक्ता गन्तुं चक्रुरथोद्यमम्। पुण्ये तिथौ शुभे लग्ने पुण्यं स्वस्ति च मङ्गलम्। कारयित्वा मुनिवरै प्रस्थितास्ते दिवौकसः। नासाय दुष्टदैत्यस्य स्वभूत्यै च नृपोत्तमम्। ते सर्वमग्नतः कृत्वा क्षीराब्धेरुत्तरं तटम्।